శ్రీ గురుచరణం శ్రీమన్నారాయణీయం దశక 46 వృత్తం వియోగిని అయి దేవపురా కిల త్వయి స్వయముత్థానశయేస్తనందయే పరిజృంభణతో వ్యపావృతే వదనే విశ్వమచష్టవల్లవీ పునరప్యత బాలకై సమం त्वयि लीला निरते जगत्पते फलसञ्जय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः अयि ते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतोरुजा भवेत् इति भीता जननी चुकोपसा अयि दुर्विनयात्मकत्वया किमु मृत्सा बत भत्स भक्षिता इति मातृगिरं चिरं विभो वितथां त्वं प्रतिजज्ञिषेहसन् अयि ते सकलैर्विनिश्चिते विमतिश्चेत् वदनं विदार्यताम् इति मातृविभत्सितो मुखं विकसत्पद्मनिभं व्यदारयः अपि मृल्लवदर्शनोत्सुकां जननीं तां बहु तर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनम् अम्बुधि क्वचिदभ्रं कुहचिद्रसातलं मनुजादनुजा क्वचित्सुरा ददृशे किं न तदा त्वदानने कलशाम्बुधिशायनं पुनः परवैकुण्ठपदादिवासिनं स्वपुरश्च निजार्भकात्मकं कतिधा त्वां न ददर्श सामुखे विकसद्भुवने मुकोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां वतातनोत् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि मां सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।